अभिवादे अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। आदौ तावत् वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रभृति देशद्वयस्य यात्रार्थं प्रस्थानं कुर्यात्। असौ एतस्मिन् क्रमे प्रथमं जापानदेशं ततः च चीनदेशं प्रति गच्छेत्। प्रधानमन्त्री जापानदेशे द्विपक्षस्तरीय वार्षिकशिखरसम्मेलने सहभागितामपि कुर्यात्। चीनदेशे च शंघाई सहयोग संघटनसम्मेलनस्य यदायोजनं जायते तत्रापि असौ सम्मिलितः भवेत्। प्रधानमन्त्री नरेन्द्र मोदी फिनलैंड गणराज्यस्य राष्ट्रपतिना अलेक्जेंडर स्टब इत्येतेन सह दूरभाषगतं संवादं साधितवान्। राष्ट्रपति स्टब इत्यसौ यूक्रेन संदर्भे संघर्षसमाधानमालक्ष्य वाशिंग्टन इत्यत्र जातानां यूरोप संयुक्तराज्य अमेरिका यूक्रेन नेतॄणाम् उपवेशनादीनां विवरणम् अथ तद्विषये स्वीयान् विचारान् अपि प्रकाशितवान्। एतदवसरे प्रधानमन्त्री मोदी संघर्षसमाधानार्थम् अथ स्थिरतायै च भारतीयं समर्थनं ख्यापितवान्। सहैव नेत्राभ्यां भारत फिनलैंड देशयोः द्विपक्षस्तरीय सम्बन्धविषयेणी प्रगतिपरा समीक्षा अपि विहिता। क्वांटम इत्येतत् सम्बद्धः प्रविधिः, 6G, कृत्रिमबुद्धिमत्ता, अन्तर्जालस्तरीया सुरक्षा इत्येतेषु विषयेषु अपि अवधानवर्धनपरा चर्चा जाता। राष्ट्रपति स्टब इत्यसौ भारतेन 26-2000 आयोक्ष्यमाणाय AI इम्पैक्ट इत्याख्याय शिखरसम्मेलनाय स्वसमर्थनं पुनरपि दृढतया प्रतिपादितवान्। प्रधानमन्त्री मोदी च राष्ट्रपतिं स्टब इत्येतं शीघ्रं पुनरपि भारतम् आगन्तुं निमन्त्रितवान्। केन्द्रीय मंत्रिमण्डलेन प्रधानमंत्री मार्ग विक्रेत्यात्मनिर्भर भारत निधि योजनायाः पुनर्घटनं विधाय एतद्गतस्य ऋणस्य अवधिः गतवर्षस्य डिसेम्बर मासस्य 31 दिनाङ्कतः प्रवर्ध्य 30-2000 मार्च मासस्य 31 दिनाङ्कं यावत् विहितः अस्ति। एवं ऋणगतावधेः विस्तारः प्रधानमन्त्रिणः नरेन्द्र मोदिना अध्यक्षतायां केन्द्रीय मंत्रिमण्डलेन सर्वथा अनुमोदितः अस्ति। एतस्यै योजनायै आहत्य प्रायः 3,300 कोटि रूप्यकाणां प्रावधानं विहितमस्ति। यदीयं लक्ष्यं 50 लक्षसंख्याकानां नवीन लाभार्थिनाम् अपि अत्र संयोजनमस्ति। एवं आहत्य 15 लक्षाधिकैककोटिसंख्याकाः लाभार्थिनः एतया योजनया उपकृताः भवेयुः। आवास नागर कार्याणां मन्त्रालयेन सह वित्तीय सेवा विभागः एतां योजनां कार्यान्वितां विधास्यति। अधुना एतस्याः योजनायाः लाभार्थिनः कोषाणां वित्तीयसंस्थादीनां च माध्यमेन ऋणस्य, रूपे क्रेडिट कार्ड इत्येतस्य च विशेषप्रपत्ररूपसौविध्यस्य लाभं समर्जयेयुः। वस्तुतः कोविड-19 इत्याख्यायाः महामार्याः काले प्रारब्धा एषा योजना अद्यावधि 68 लक्षसंख्याकान् विक्रेतॄन् यावत् प्राप्ता अस्ति। अथ 96 लक्षाधिकरूप्यकात्मकं ऋणं च एतया योजनया सम्प्रापितमपि। अपर निर्णयानुगुणं च केन्द्रीय मंत्रिमण्डलेन 30-2000 वर्षे आयोक्ष्यमाणानां राष्ट्रमण्डलक्रीडानां भारतीय आयोजनसहभागिता अपि अनुमता। केन्द्रीय मंत्रिमण्डलेन आयोजनातिथेय सम्बन्धिपत्रे सति हस्ताक्षरिते सम्बद्धानां मन्त्रालयानाम् अन्येषां विभागानां च पक्षतः प्रत्यभूत्यर्पणे जाते अथ आयोजनोद्घोषविषये ख्यापिते च सति गुजरात राज्य प्रशासनाय अनुदानं प्रापयितुमपि अनुमतिः दत्ता। ध्यातव्यमस्ति यत् एतासु राष्ट्रमण्डलक्रीडासु 270 देशानां क्रीडकाः भागं निर्वहेयुः। तैः सह प्रशिक्षकाः, प्रविधिपराः अधिकारिणः, पर्यटकाः, जनसञ्चारप्रतिनिधयः अपि भारतं प्रति आगच्छेयुः। एतेन स्थानीयवाणिज्यक्षेत्रगतं नूनं प्रवर्धनं दृष्टिगतं भवेत्। अवधातव्यमस्ति यत् अहमदाबादनगरम् एतासां क्रीडानाम् आयोजनं तदा कुर्यात्। बायो E3 इत्यस्य अभियानस्य एकवर्षस्य सम्पूर्तेः अवसरे नवदिल्ल्याम् आयोजितं कार्यक्रमं सम्बोधयन् विज्ञानप्रविधिराज्यमन्त्री डॉ जितेन्द्र सिंहः अवदत् यत् 14-2000 परं बायो स्टार्टअप्स, बायोटेक इकोनॉमी इत्येतयोः क्षेत्रयोः महती प्रगतिः जाता इति। तेन उक्तं यत् प्रधानमन्त्री नरेन्द्र मोदी जैव प्रविधिविषये विशेषतः अवधानं करोति। प्रधानमन्त्रिणा स्वतन्त्रता दिवसावसरे राष्ट्रवासिनः सम्बोधयता एतं विषयम् अङ्गीकृत्य आह्वानं विहितमासीत्। The Honourable Prime Minister had made a mention of Bio E3 policy and done that quite elaborately, very convincingly, because when Prime Minister speaks something in his Independence Day, it not only becomes a declaration of intent for the government in place, but is also taken very seriously across the country and even outside.
and also sets the priority of the government in place. And therefore, one day later, he suggested to me that now, to live up to the tall order that Prime Minister has placed before us, we should be doing something. So I said, okay, you create something, and I'm glad that he's very innovatively come out with this idea, which will be very engagingly involving the youth of this country. तावत् प्रधानमंत्री कार्यालयस्य प्रधान वैज्ञानिक परामर्शदः प्रोफेसर अजय कुमार सूद इत्यस्य अनुसारेण जीवविज्ञानं केवलं पाठ्यपुस्तकानां विषयः एव न प्रत्युत भारतं विकसितराष्ट्रं विधातुं शक्तिसंभृतं साधनमात्रमस्ति इति। Biology is no longer a subject in textbooks as it used to be in my times, but it is also becoming a very powerful tool to shape the future of India and its youth. And through BioE3, India has taken a strategic step towards building a green, clean and prosperous nation. And this vision actually goes beyond economic growth because it creates an Atmanirbhar Bharat by using biotechnology to address a large number of areas such as public health, protecting the environment and fighting climate change. संयुक्त राज्य अमेरिका द्वारा भारत देशार्थं प्रकाशितं वाणिज्यकरम् आलक्ष्य भाजपेति दलस्य राष्ट्रीय प्रवक्ता जफर इस्लाम इत्यसौ वक्तव्यं प्रकाशितवान्। असौ उक्तवान् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे देशस्य अर्थव्यवस्था दृढा जायमाना अस्ति। 14,200 अनन्तरं प्रधानमन्त्री अर्थव्यवस्थायाः आधारसंरचनायां यथायोग्यं परिष्कृतिं कारितवान्। तस्मात् हि अधुना भारतं तादृश्यां सुस्थित्याम् अस्ति यस्यां सर्वस्थितिषु सर्वसमाह्वानानि असौ स्वीकर्तुं शक्नोति इति। राष्ट्रीय स्वयंसेवक संघस्य शतवर्षपूर्तिप्रसंगे नवदिल्लीस्थिते विज्ञानभवने आयोज्यमानायां व्याख्यानमालायां संघप्रमुखः मोहन भागवतः विविधविषयेषु वक्तव्यं प्रकाशितवान्। संविधानस्य प्राधान्यं ख्यापयन् असौ एतस्य अनुसरणाय लोकान् विशेषतः प्रार्थितवान्। हर हालत में संविधान, नियम, कानून इसका पालन करके चलना। कोई भड़काऊ बात हो गई, कानून हाथ में नहीं लेना। उसने हमको चिढ़ाया, उसमें हमारा अपमान किया, उसने हमारे श्रद्धा को गाली दी, इसलिए हम उसको ये नहीं, ये है ना तो ये गुनाह है, गुनाह है, पुलिस में जाओ। पुलिस कुछ करे इसके लिए थोड़ा सा छोटा सा आंदोलन करना पड़े, करो। तरीके हैं, ये सारे विरोध करने के तरीके हैं। अपवाद केवल एक है, अभी सामने प्राण पर ही संकट है, कुछ किया नहीं तो मारा ही देगा, तब तो आत्मसंरक्षण का अधिकार सबको है। लेकिन सामान्य रूप से कुछ भी प्रोवोकेशन हुआ कि तुरंत टायर जलाओ, पत्थर फेंको, ये नहीं होना चाहिए। हाथ में कानून लेके बात नहीं करनी चाहिए। भारतीय जनता पार्टी इत्येतस्य दलस्य प्रवक्ता गौरव भाटिया इत्यसौ एम.के. स्टालिन् इत्येतस्य मतचौर्यगतं वक्तव्यमालक्ष्य उक्तवान् यत् कांग्रेसदलम् एतादृशान् जनान् महनीयप्रचारकत्वेन नियोजयति ये वस्तुतः बिहारस्य आत्मगौरवविषये एव क्षतिं प्रापयन्ति इति। डीएमके के दयानिधि स्टालिन कहते हैं कि बिहारी तो तमिलनाडु में शौचालय साफ करने आता है। आज स्टालिन जी वही डीएमके के नेता जिन्होंने गाली दी, आज स्टालिन बिहार में थे। क्या संदेश देना चाहती है कांग्रेस पार्टी, आरजेडी, कि जो बिहारियों का अपमान करेगा, उनकी अस्मिता को ठेस पहुंचाएगा, उनको स्टार प्रचारक बना दिया जाएगा। संस्कृत विद्वान् कविः कथाकारः प्रबुद्धः समीक्षकः कथासरित् श्रीनाट्यमिति पत्रिकयोः स्वनामधन्यः सम्पादकः अथ कोलकातानगरस्य नरेन्द्रपुर रामकृष्ण मिशन आवासीय स्वशासित महाविद्यालय इत्यत्र संस्कृतविभागाध्यक्षः च डॉ नारायणदासः संस्कृताय ऐषमः अरविन्द सम्मानेन सभाजितः जातः। पश्चिमबङ्गालराज्यस्य अत्यन्तं विशिष्टं संस्कृतसम्माननं हि एतत् अरविन्दभवनपक्षतः प्रतिवर्षं संस्कृतक्षेत्रे विशिष्टयोगदानार्थं प्रखराय संस्कृतविदुषे प्रदीयते। अचिरादेव पश्चिमबङ्गालराज्यस्य राज्यपालः डॉ सी.वी. आनन्दबोस् इत्यसौ अङ्गवस्त्रमानपत्राद्योढोकनैः सह एतत् सम्माननं दासवर्याय समर्पितवान्।
अन्ते तावत् प्रमुखवार्ताः। अद्य प्रभृति देशद्वयस्य यात्रार्थं प्रस्थानं कुर्यात् प्रधानमन्त्री नरेन्द्र मोदी। जापानदेशे भविष्यति द्विपक्षस्तरीय वार्षिकशिखरसम्मेलनम्। अथ चीनदेशे च शंघाई सहयोग संघटनोपवेशने अपि करिष्यति असौ सहभागिताम्। प्रधानमन्त्री नरेन्द्र मोदी फिनलैंड राष्ट्रपतिना सह कृतवान् दूरभाषाश्रितं संवादं। यूक्रेन संघर्षे शान्तिपूर्ण समाधानार्थं प्रधानमन्त्रिणः बलं। द्विपक्षीय सम्बन्धेषु अपि अभवत् चर्चा। छत्तीसगढ़ राज्यस्य बीजापुरे 30 नक्सलवादिभिः कृतम् आत्मसमर्पणम्। प्रशासनस्य योजनाभ्यः प्रभावितः सन्तः ते जीवनस्य मुख्यधारायां प्रत्यागमनपरं निर्णयं स्वीकृतवन्तः। जम्मू कश्मीर पंजाब राज्ययोः अधिकवृष्टिवशात् स्थितिः गम्भीरा। हिमाचल प्रदेशे तावत् अधुना वृष्ट्या कथञ्चित् लभ्यमाना शान्तिः। परं शिमला हमीरपुर ऊना इत्येतेषु जनपदेषु पुनरपि अधिकवृष्टेः अस्ति सम्भावना। अथ संयुक्तराज्य अमेरिकादेशस्य मिनियापोलिस् इत्याख्यस्य गिरिजागृहस्य अन्तः गोलिकाप्रहरणपरं प्रकरणम्। 2 विद्यालयीयौ छात्रौ हतौ 17 जनाः च आहताः। 23 वर्षदेशीयः गोलिकाप्रहारकः तावत् आत्मघातं विहितवान्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।